वाल्मीकीय रामायणं वालकांडं अथ षट्त्रिंशः सर्गः। उक्तवाक्ये मुनौ तस्मिन् त्रिभौ राघव लक्ष्मणौ प्रतिनद्य कथां वीरा वुचु तूर्मुनि पुंगवं धर्मयुक्तमिदं ब्रह्मन् कथितं परमं त्वया दुहितुः शैलराजस्य ज्येष्ठया वक्तुमर्हसि। विस्तरं विस्तरज्ञोऽसि दिव्यमानुषसंभवं त्रिन्पथो हेतुना केन प्लावा यल्लोकपावणि कथं गङ्गात्रिपथगा विश्रुता सरिदुत्तमा त्रिषु लोकेषु धर्मज्ञ कर्मभिः कैः समन्विता तथा बुव्रति काकुत्स्थे विश्वामित्रस्तपोधनः निखिलेन कथां सर्वा मृषिमध्ये नवेदयत्। पुरा रामा कृतोद्वाह सितिकंठो महातपः दृष्ट्वा च भगवान् देवीं मैथुनायोपचक्रमे तस्य संक्रीडमानस्य महादेवस्य धीमतः सितिकंठस्य देवस्य दिव्यं वर्षशतं गतं न चापि तनयो राम तस्य मासित परंतप सर्वे देवः समुद्युक्ता पिता महापुरोगमः। यदि ह्योत्पद्यते भूतं कस्तत् प्रति सहिष्यति अभिगम्य सुरः सर्वे प्रणिपत्ये दमब्रुवन् देवदेव महादेव लोकस्यास्य हिते रत सुराणां प्रणिपातेन प्रसादं कर्तुमर्हसि। न लोकाद्धारयिष्यन्ति तव तेजः सुरोत्तम ब्राह्मेण तपसा युक्तो देव्या सह तपश्चर त्रैलोक्य हितकामार्थं तेजस्तेजसि धारय रक्ष सर्वानिमान् लोकान् नालोकं कर्तुमर्हसि। त्रैलोक्य हितकामार्थं तेजस्तेजसि धारय रक्ष सर्वानिमान् लोकान् नालोकं कर्तुमर्हसि। देवतानां वचः श्रुत्वा सर्वलोको महेश्वरः बाढमित्यब्रवीत् सर्वान् पुनश्चेदमुवाचः धारयिष्याम्यहं तेजस्तेजस्यैव सहो मया त्रिदशाः पृथिवी चैव निर्वाणमधिगच्छतु यदीदं क्षुभितं स्थानान् मम तेजोऽध्यनुत्तमं धारयिष्यस्ति कस्तन्मे ब्रुवन्तु सूरसत्तमः। एव मुक्तस्ततो देवः प्रत्युच्चुर्विषभध्वजं यत्तेजः क्षुभितं ह्याद्य तद्धरा धारयिष्यति। एव मुक्तः सुरपतिः प्रमुमोचो महाबलः तेजसा पृथिवी येन व्याप्त्या सगिरिकानना ततो देवः पुनरीद मुचश्चापि हुतासनम् आविश त्वं महातेजो रौद्रं वायुसमन्वितः तदग्नीना पुनर्व्याप्तं संजातं श्वेतपर्वतं दिव्यं स्वरवणं चैव पावकादित्यसंनिभं यत्र जातो महातेजः कार्तिकेयोऽग्निसंभवः अथो मां च शिवं चैव देवा सरसिगणास्तथा पूजयामासुरस्त्यर्थं सुप्रीतमनसस्तदा। अथ शैलसुता राम त्रिदशानिदमब्रवीत् समुन्यूरसपत्सर्वान् क्रोधसंरक्तलोचना यस्मान्निवारिता चाहं संगता पुत्रकाम्यया अपत्यं स्वेषु दारेषु नोत्पादयितुमर्हत। अद्य प्रभृति युष्माकमप्रजः सन्तु पत्नयः। एव मुक्त्वा सुरान् सर्वान् ससाप पृथिवीमपि अवणेनैकरूपा त्वं बहुभार्या भविष्यसि न च पुत्रकृतां प्रेतिं मत्क्रोध कलुषीकृता प्राप्स्यसि त्वं सुदुर्मेधो मम पुत्रमणिच्छति। त्वान् सर्वान् पीडितान् दृष्ट्वा सुरान् सुरपतिस्तदा गमनायोपचक्राम दिशं वरुणपालितां स गत्वा तप आतिष्ठत् पार्श्वे तस्योत्तरे गिरेः हिमवत्प्रभवे शृङ्गे सह देव्या महेश्वरः। एष ते विस्तरो राम शैलपुत्र्या निवेदितः गङ्गायाः प्रभवं चैव शृणु मे सह लक्ष्मणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षट्त्रिंशः सर्गः।